स्तंभादिज्ञानम् अन्यथा भूतमिति अनुमीयते। तत्र पूर्वपक्षी योगाचारः उक्तवान् स्वाप्नप्रत्ययवत् स्तंभादिप्रत्ययाः अपि मिथ्याभूताः भ्रान्तिरूपाः इति उक्तवान्। तत्र उच्यते प्रत्ययत्वाविशेषात् त्वदीयमपि अनुमानं मिथ्या स्यात्। प्रत्ययत्वात् स्तंभादिप्रत्ययाः मिथ्याभूताः इत्युक्तौ तव अनुमानम् अस्ति किल, सर्वं ज्ञानं मिथ्या इति त्वदीया या अनिमितिः वर्तते सापि अनिमितिः मिथ्या स्यात्। तर्हि सर्वं ज्ञानं मिथ्या इति अनिमितिः मिथ्या चेत् भ्रमश्चेत् तर्हि सर्वं सर्वस्य ज्ञानस्य मिथ्यात्वं न सिद्ध्यति, सत्यत्वं सिद्ध्यति। सर्वं ज्ञानं मिथ्या भ्रान्तिः इति ज्ञानम् इति अनिमितिः इति भ्रान्तिः तर्हि किम् आयाति, विषयस्य असत्यत्वम् आयाति। विषयः कः, सर्वस्य ज्ञानस्य मिथ्यात्वं, सर्वस्य ज्ञानस्य मिथ्यात्वं न सिद्ध्यति इति आशयः। मिथ्यात्वग्राहिणः अनुमानस्य अमिथ्यात्वे, मिथ्यात्वग्राहकस्य अनुमानस्य यदि मिथ्यात्वं नास्ति इत्युच्यते तर्हि तत्रैव हेतुर्व्यभिचारः। प्रत्ययत्वरूपहेतुः तत्र वर्तते, प्रत्ययत्वरूपहेतुः तत्र वर्तते। कुत्र वर्तते, सर्वं ज्ञानं मिथ्या इति अनिमितौ प्रत्ययत्वरूपहेतुरस्ति, परन्तु तस्याम् अनिमितौ मिथ्यात्वं नास्ति। मिथ्यात्वाभाव अभाववति अनिमित्याख्य ज्ञाने प्रत्ययत्वरूपहेतोः सत्वात् साध्याभाववति हेतोर्वर्तमानत्वाद् व्यभिचारः। तस्मात् सूक्तं यस्य च दुष्टं करणं यत्र च मिथ्येति प्रत्ययः स एव असमीचीनः प्रत्ययो नान्यः। इदं भाष्यं। यस्य च दुष्टं करणं यत्र वा इति पाठः अस्ति, यत्र च मिथ्येति प्रत्ययः स एव असमीचीनः प्रत्ययो नान्यः। तस्मात् इदं निगमनं किञ्चित् सावधानं पश्यन्तु। तस्माद् अव्यभिचारात् प्रत्यक्षं न परीक्षितव्यं, तस्य निमित्तपरिष्टिः इति सूत्रं। तदारभ्य औत्पत्तिकस्तु शब्द सत्संप्रयोगे पुरुषस्य इन्द्रियाणां बुद्धिजन्म तत्प्रत्यक्षमनिमित्तं विद्यमानोपलम्भत्वात् औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः इति सूत्राणि वर्तन्ते। तत्र तस्य निमित्तपरिष्टिः इति सूत्रं व्याख्यातवान् भाष्यकारः। तस्य निमित्तपरीक्षा क्रियते, तस्य धर्मस्य निमित्तं परीक्ष्यते, प्रमाणं परीक्षते इत्युक्तवान्। उपवर्षस्तु वृत्तिकारः न इति योजितवान्। तस्य निमित्तपरिष्टिः न, निमित्तं न परीक्षितव्यं, प्रत्यक्षादिकं न परीक्षितव्यं। तदेव वदति प्रत्यक्षं तत्संप्रयोगे तत्सतोः व्यत्ययः, तत् संप्रयोगे पुरुषस्य इन्द्रियाणां बुद्धिजन्म सत्प्रत्यक्षम्। एवञ्च किं भवति, प्रत्यक्षप्रमाणं कदापि न व्यभिचरति, प्रत्यक्षप्रमाणं न व्यभिचरति, अतः तत् न परीक्षितव्यं। नाम प्रत्यक्षप्रमाणं धर्मे भवति वा न वा इति न परीक्षितव्यं। प्रत्यक्षं तु कदापि न व्यभिचरति, तस्य परीक्षा न कर्तव्या। तत्र कदाचित् प्रत्यक्षप्रमाणं व्यभिचरति इति मन्यताम्। प्रत्यक्षं प्रमारूपं भ्रान्तिरूपम् इति यदि द्विधा वर्तते इति मन्यताम्, तदानीं प्रत्यक्षप्रमाणं परीक्षणीयं। भोः, प्रत्यक्षप्रमाणं तत्र प्रमारूपं भवति वा भ्रमरूपं भवति वा, प्रत्यक्षप्रमाणं कीदृशम् इति परीक्षा कर्तव्या। प्रत्यक्षप्रमाणं सर्वदा अव्यभिचरति, अव्यभिचारी। प्रत्यक्षप्रमाणस्य विषये वयं जानीमः, प्रसिद्धं तत्। अव्यभिचारित्वेन प्रत्यक्षम्, अव्यभिचारित्वेन प्रत्यक्षप्रमाणं प्रसिद्धं वर्तते। तस्य किमर्थं परीक्षा कर्तव्या? प्रत्यक्षस्य सत्संप्रयोगजन्यत्वलक्षणेन लोकसिद्धेन अव्यभिचारम् उक्त्वा इति अस्ति। भोः, तत्सतोः व्यत्ययः किल वृत्तिकारमते उक्तः। वृत्तिकारमते तत्सतोः व्यत्ययः किल उक्तः। तर्हि भवता कथं तत्र सत्संप्रयोगे इति उच्यते? अधुना तु वृत्तिकारमतमेव उपपादयति किल।
वृत्तिकारमतमेव तत्र समापितं तत्र सत्यं तत्संप्रयोगे पुरुषस्येन्द्रियाणां बुद्धिजन्म सत्प्रत्यक्षम् इति तत्सतोः व्यत्ययः कृतः किं तस्य अभिप्रेतं वृत्तिकारस्य उपवर्षस्य इति चेत् प्रत्यक्षं प्रसिद्धम् अतः न परीक्षणीयं प्रसिद्धत्वात् प्रत्यक्षं न परीक्षणीयं तत्पूर्वकत्वात् अनुमानादिकमपि न परीक्षणीयं ज्ञातं वा तत्र सर्वं स्वतः प्रमाणं प्रत्यक्षं न परीक्षणीयं प्रत्यक्षपूर्वकत्वात् अनुमानादिकमपि परीक्षणीयम् अतः शास्त्रमपि न परीक्षणीयम् इति कथयितुरभिप्रायः कः चोदनालक्षणोऽर्थो धर्मः इति सूत्रं तत्र शास्त्रप्रमाणकत्वम् उक्तं धर्मस्य तद्विषये किमर्थं परीक्षणीयम् इति पृच्छति उपवर्षः तत्तु शास्त्रं तु न व्यभिचारी वर्तते किमर्थं परीक्षणीयम् इति तस्य अभिप्रायः सिद्धान्ती तावत् परीक्षणीयम् इति स्वीकरोति वृत्तिकारमते तु परीक्षा न कर्तव्या इति इदानीम् अनुमानादेरपि अव्यभिचारार्थं लोकसिद्धमेव लक्षणमाह भाष्यकारः आह प्रत्यक्षं तावत् न व्यभिचरति इत्युक्तं प्रत्यक्षस्य लक्षणं सूत्रकारे उक्तवान् सूत्रकारे एव तत्सतोः व्यत्ययेन आभास असंकीर्णं प्रत्यक्ष लक्षणम् उक्तं तदिति अव्ययं तेन संयोगात् तेन संप्रयोगात् इति उक्तमस्ति तदिति अव्ययम् अवगतं वा तदिति अव्ययं तेन संप्रयोगात् इति वक्तव्यं तत्र अनुमानं ज्ञातसम्बन्धस्य एकदेशदर्शनात् एकदेशान्तरे असन्निकृष्टेऽर्थे बुद्धिः इति भाष्यम् पश्यतु इदं सर्वम् उपवर्षमतेनैव उपवर्षमत अनुवादकाले एव भाष्यकारः अनुमानादीनां लक्षणम् उक्तवान् तत्र कश्चन प्रश्नः भवति सूत्रे प्रत्यक्षस्य लक्षणम् उक्तम् अनुमानादीनां लक्षणं नोक्तं किल अनुमानादीनां लक्षणं नोक्तं कुतः इति चेत् तत्र स्वमते तु चिन्ता नास्ति भाष्यकारमते चिन्ता नास्ति भाष्यकारः किं वदति प्रत्यक्षम् अनिमित्तमिति वदति भाष्यकारमते प्रत्यक्षस्य परीक्षा कृता प्रत्यक्षं न निमित्तं धर्मे शास्त्रमेव निमित्तमिति वक्तुं प्रत्यक्षस्य विषये आनीतं परन्तु उपवर्षस्तु किं वदति प्रत्यक्षस्य अनिमित्तत्वं वक्तुं उपवर्ष व्याख्यानं नास्ति उपवर्षः प्रत्यक्षं न परीक्षणीयमिति वदति लक्षणपरतया व्याचख्यौ उपवर्षः लक्षणपरतया व्याख्यानं कृतवान् तर्हि उपवर्षमते कथं सङ्गच्छते उपवर्षमते प्रश्नः वर्तते प्रत्यक्षस्य लक्षणम् उक्तं किल अनुमानस्य लक्षणम् उच्यतां कुतः अनुमानस्य लक्षणं सूत्रेण उक्तम् इति चेत् तत्र वदति प्रत्यक्षस्य लक्षणम् उक्तं चेत् अनुमानस्य लक्षणम् अस्माभिरेव द्रष्टव्यं सूचनात् सूत्रं प्रत्यक्षस्य लक्षणम् उक्तं चेत् अनुमानस्य लक्षणमपि अस्माभिः स्वयमेव द्रष्टव्यम् इति एकं समाधानम् अवगतं वा एकं समाधानम् अथवा तत्र प्रत्यक्षम् अव्यभिचारी इत्युक्तौ अव्यभिचारित्वात् प्रत्यक्षं न परीक्ष्यं चेत् अनुमानादिकमपि अव्यभिचारित्वात् न परीक्ष्यम् इति कथ्यते इति यथा तथा वास्तु तत्र भाष्यकारः इदानीं लोकसिद्धमेव लक्षणम् आह भाष्यकारः लोकसिद्धं लक्षणम् आह अनुमानं ज्ञातस परीक्षणीयं न परीक्षणीयम् इत्यत्रैव व्यत्यासः मतभेदः एव मतभेदः परन्तु लक्षणादिकम् लक्षणादिकं सर्वं समानमेव तत् स्वीकृतम् अत एव विस्तरेण भाष्यकारः वर्णयति किल अनुमानं ज्ञातसम्बन्धस्य इति अस्ति इदं तु भवन्तः स्पष्टमेव जानन्ति वह्निमान् धूमाद् इत्यत्र अनुमानं भवति तत्र ज्ञातसम्बन्धस्य धूमस्य वह्नेश्च सम्बन्धः ज्ञातः ज्ञातसम्बन्धस्य इत्यत्र विशेष्यं किं ज्ञायते वा ज्ञातः सम्बन्धः व्याप्तिरूपः यस्मिन् धर्मिणि दृष्टान्तधर्मिणि पुरुषेण ज्ञातः ज्ञातसम्बन्धस्य पुरुषस्य इति ज्ञातसम्बन्धस्येति पुरुषस्य विशेषणं
ಏಕದೇಶಸ್ಯ ಧೂಮಸ್ಯ ವ್ಯಾಪ್ಯಸ್ಯ ದರ್ಶನಾತ್ ಏಕದೇಶಾಂತರೆ ವಹ್ನೌ ಬುದ್ಧಿ ತತ್ರ ಅಸನ್ನಿಕೃಷ್ಟೇರ್ಥೇ ಬುದ್ಧಿ ಇತ್ಯುಕ್ತಂ. ಇದಂತೂ ಪ್ರಸಿದ್ಧಂ ಪದ್ಯಂ ವರ್ತತೆ. ಅಸನ್ನಿಕೃಷ್ಟ ಪದೇನ ಸನ್ನಿಕರ್ಷಾ ಭಾವಃ ಉಕ್ತಃ. ಸಂಬಂಧೋ ವ್ಯಾಪ್ತಿರಿಷ್ಟಾತ್ರ ಲಿಂಗಧರ್ಮಸ್ಯ ಲಿಂಗಿನ ಇತಿ ಶ್ಲೋಕವಾರ್ತಿಕಂ. ಸಂಬಂಧೋ ವ್ಯಾಪ್ತಿರಿಷ್ಟ ಅತ್ರ ಲಿಂಗಧರ್ಮಸ್ಯ ಲಿಂಗಿನ ಇತಿ ಉಕ್ತಂ. ವ್ಯಾಪ್ಯಸ್ಯ ಗಮಕತ್ವಂತು ವ್ಯಾಪಕಂ ಗಮ್ಯಮಿಷ್ಯತೆ. ಯೋ ಯಸ್ಯ ದೇಶಕಾಲಾಭ್ಯಾಂ ಸಮೋ ನ್ಯೂನೋಪಿ ವಾ ಭವೇತ್ ಸವ್ಯಾಪ್ಯೋ ವ್ಯಾಪಕಸ್ತಸ್ಯ ಸಮೋ ವಾಪ್ಯಧಿಕೋಪಿ ವಾ. ಅತ್ರ ವ್ಯಾಪ್ತಿ ವಿಷये ಭಾಟ್ಟಮತಂ ಅಧಿಕಂ ನಾಸ್ತಿ, ಪರಂತು ಕಿಂಚಿತ್ ವಿಲಕ್ಷಣಂ ವರ್ತತೆ. ಅಹಂ ಮೂಲದರ್ಶನೇನ ಮೂಲಸ್ಯ ಶಾಸ್ತ್ರದೀಪಿಕಾ ಗ್ರಂಥस्य दर्शनेन किञ्चित् विवृणोमि. व्याख्याने अत्रैव सिद्धान्तचन्द्रिका व्याख्याने मया पूर्वं दृष्टमस्ति. तद् अनन्तरं वक्ष्यते. तत्र एते श्लोकाः वार्तिके वर्तमानाः प्रसिद्धाः. संबंधो व्याप्तिरिष्टात्र लिंगधर्मस्य लिंगिना. संबंधशब्देन व्याप्तिः उच्यते इत्यत्र वार्तिकं प्रमाणीकृतं वर्तते. यो यस्य देशकालाभ्यां व्याप्यस्य गमकत्वं तु व्यापकं गम्यमिष्यते. यो यस्य देशकालाभ्यां समो वाप्यधिकोऽपि वा समो न्यूनोऽपि वा भवेत् स व्याप्यः. व्यापकः तस्य समो वाप्यधिको भवेत् समो वाप्यधिकोऽपि वा इति. अयं श्लोकः वेदान्तदेशिकैरपि न्यायपरिशुद्धौ उदाहृतः. अत्र इदं वार्तिकं स्पष्टमस्ति. व्याप्यस्तु समः भवति अथवा न्यूनः भवति. सत्तावान् जातेः इत्यस्ति. जातिः सत्ता समा वर्तते. यत्र यत्र सत्ता वर्तते अत्र जातिरस्ति, यत्र जातिरस्ति अत्र सत्ता वर्तते. समा जातिः समा. वह्निमान् धूमादित्यत्र धूमः समः नास्ति. यत्र यत्र धूमः अस्ति तत्र वह्निरस्ति, यत्र वह्निरस्ति तत्र धूमो नास्ति. अयो गोळके तप्तायः पिण्डे. अतः समो न्यूनोऽपि वा भवेत् स व्याप्यः. व्यापकः कः भवति? समः भवति अथवा अधिकः भवति. व्यापकः अधिकदेशवर्ती भवति. अस्तु, तत्र असन्निकृष्ट अत्र इदानीं कश्चित् प्रश्नः भवति. अग्निशोमीय हिंसा अधर्मः. हिंसात्वात् ब्रह्महत्यावत् अग्निशोमीय हिंसा अधर्मः. हिंसात्वात् ब्रह्महत्यादिवत्. ब्रह्महत्या अधर्मः किल, तत्र संशयः नास्ति. तद्वत् अग्निशोमीय हिंसा अपि अधर्मः इति कश्चन अनुमानं कृतवान्. तत्र किम् उक्तम्? उपाधिः दोषः, सोपाधिकत्वं वर्तते. तत्र अग्निशोमीय हिंसा अधर्मः इत्यत्र निषिद्धत्वम् उपाधिः. पश्यतु, साध्यव्यापकत्वे सति साधन अव्यापकत्वम् उपाधित्वं. साध्यं भवति अधर्मत्वं. यत्र यत्र अधर्मत्वं तत्र तत्र निषिद्धत्वं वर्तते. अग्निशोमीय हिंसायास्तु तत्र पक्षे तावत् अग्निशोमीय हिंसायां किमस्ति? हिंसात्वमस्ति, परन्तु निषेधः नास्ति. अग्निशोमीय हिंसा न कर्तव्या इति तु नास्ति किल इति वदन्ति. प्रसिद्धः कश्चन श्लोकः वर्तते. अन्ये परप्रयुक्तानां व्याप्तीनाम् उपजीवकाः तैः दृष्टैरपि नैवेष्टा व्यापक अंशावधारणा. अयं श्लोकः उदयनाचार्यैः उदाहृतः तृतीयस्तबके. अन्ये नाम उपाधिभूताः परप्रयुक्तानां सोपाधिकाः परप्रयुक्तानां व्याप्तीनाम् उपजीवकाः. तत्र निषिद्धत्वम् उपाधिरित्युक्तं किल. पर निषिद्धत्व परेण निषिद्धत्वेन प्रयुक्तानां व्याप्तीनाम् उपजीवकाः ते भवन्ति. के? हिंसात्वादयः हेतवः. तैः दृष्टैरपि तैः हेतु आभासैः दृष्टैः अपि तेषां दर्शनम् अस्ति चेदपि व्यापकम् अधर्मत्वम् अस्माभिः अवधारयितुं न शक्यते.
व्यापकांशावधारणा व्यापकांशस्य अवधारणम् अनुमितिः भवितुं नार्हति सोपाधिकत्वस्थले उपाधिगतः व्याप्तिविशेषः उपाधौ वर्तमाना व्याप्तिः अत्र आनीयते इति इदं सर्वं मया तत्र उक्तमस्ति शक्यते चेत् शृण्वन्तु उपाधिः यत्र वर्तते तत्र उपाधौ व्याप्तिर्भवति अत्र सोपाधिकतया नियतः सम्बन्धो व्याप्ति नो नो किं भवति निरुपाधिकतया नियतः सम्बन्धः व्याप्तिः इति वेदान्तदेशिकैः उक्तमस्ति मूलं तत्र तत्त्वचिन्तामणाम् अपि अनौपाधिकः सम्बन्धो व्याप्तिरिति प्रसिद्धं व्याप्तिलक्षणं प्राचीनाः उपाधिरहितत्वमेव व्याप्तिलक्षणम् इति वदन्ति नवीनग्रन्थेषु एव अन्यथा उक्तमस्ति अनौपाधिकः सम्बन्धो व्याप्तिः इति चिन्तामणिकाराः अपि पूर्वपक्षव्याप्तिप्रकरणे लिखन्ति तत्र अविनाभावो व्याप्तिः अनौपाधिकः सम्बन्धो व्याप्तिः इत्यादिकं तु बहु वर्तते इदं सर्वं तु सुलभीकर्तुमेव इदानीन्तनव्याप्तिलक्षणानि सन्ति अस्तु असन्निकृष्टेऽर्थे बुद्धिः एकं वर्तते तत्र असन्निकृष्टग्रहणं गृहीतग्राहित्ववारणार्थं बाधकप्रत्ययवारणार्थम् असन्निकृष्टवाचा च द्वयमत्र जिहासितं ताद्रूप्येण परिच्छित्तिः तद्विपर्ययतोऽपि वा इति वार्तिकम् असन्निकृष्टवाचा च शास्त्रविषयेपि असन्निकृष्टपदमस्ति अत्रापि असन्निकृष्टपदमस्ति तत्र ताद्रूप्येण परिच्छेदः ताद्रूप्येण नाम अनुमाने यः विषयः वर्तते येन रूपेण अनुमातव्यः विषयः सः विषयः तेनैव रूपेण पूर्वं ज्ञातश्चेत् अनुमानं न प्रवर्तते यः विषयः अनुमातव्यः वर्तते सः विषयः पूर्वं बाधितश्चेत् अनुमानं न प्रवर्तते न हि करिणि दृष्टे चीत्कारेण तम् अनुमिमते अनुमातारः वाचस्पतिमिश्रः अवदन् करिणि दृष्टे करिणी इति किमर्थम् उक्तं गजः महान् भवति महान् गजः दृष्टश्चेत् तदनन्तरम् अनुमानं प्रवर्तते वा घटः पटः कुड्यं कुसूलम् इदं सर्वं कदाचित् न दृष्टम् इति मन्यताम् गजः न दृष्टः इति भवति वा अतः न हि करिणि दृष्टे इति उक्तवन्तः अतः असन्निकृष्टेऽर्थे बुद्धिः इत्युक्तं तत्र विवरणं करोति पश्यतु यस्य यादृशस्य नाम यद्धर्मविशिष्टस्य तत्र यादृक् इति शब्दः वर्तते किल धर्मपरः यस्य यादृशस्य यद्धर्मविशिष्टस्य येन धूमत्वविशिष्टस्य इत्यपि न वक्तव्यम् अविच्छिन्नमूलत्वविशिष्टधूमत्वविशिष्टस्य अविच्छिन्नमूलां धूमरेखां पश्यति विशिष्टस्य येन यादृशेन वह्नित्वविशिष्टेन सह साक्षाद् वा प्रणाड्या वा यादृशसम्बन्धः साक्षात् भवति प्रणाड्या नाम परम्परया प्रणाड्या वा यादृशसम्बन्धः तत्र साक्षाद् वा प्रणाड्या वा यादृशसम्बन्धः तत्र सम्बन्धः दृष्टः संयोगः दृष्टः समवायः दृष्टः साक्षात् सम्बन्धः दृष्टः एकार्थसमवायः दृष्टः सत्तावान् जातेः इत्यत्र एकार्थसमवायः दृष्टः जातिः यत्र समवायसम्बन्धेन अस्ति जातिर्यत्र समवायसम्बन्धेन अस्ति तत्र सत्तापि समवायसम्बन्धेन अस्ति जातिः यत्र समवायसम्बन्धेन अस्ति तत्र सत्तापि समवायसम्बन्धेन अस्ति अतः एकार्थसमवायः वैशेषिक दर्शने संयोगी समवाय इत्यत्र लैंगिकम् इत्यत्र एकार्थसमवाय अपि उक्तं वर्तते कार्यकारणत्वमपि सम्बन्धः अयं कार्यकारणत्वं नाम कार्यकारणभावः सम्बन्धः ये दृष्टान्तधर्मिषु नियतो ज्ञातः नियमेन ज्ञातः तं तादृशं साध्यधर्मिषु दृष्टवतः तं तादृशं हेतुं साध्यधर्मी इति पक्षस्य नाम दृष्टान्तधर्मी नाम महानसादिः साध्यधर्मी शब्देन पक्षः गृह्यते
दृष्टवतः तस्मिन् तादृशे तादृशे तादृश संबंध संबंधिनी प्रबलेन प्रमाणेन तादृश संबंध संबंधिनी अत्र पश्यतु दृष्टवतः साध्य धर्मिषु दृष्टवतः पुरुषस्य तस्मिन् तादृशे नाम येन यादृशेन सह इत्युक्तं किल येन यादृशेन सह इत्युक्तं किल तस्मिन् तादृशे तादृश संबंध संबंधिनी प्रबल प्रमाणेन ताद्रूप्य तद्विपर्ययाभ्याम् अपरिच्छिन्ने या बुद्धि सा अनुमानम् अवगतं वा ताद्रूप्य तद्विपर्ययाभ्याम् अपरिच्छिन्ने या बुद्धिः सा अनुमानं भवति प्रबलेन प्रमाणेन ताद्रूप्य तद्विपर्ययाभ्याम् अपरिच्छिन्ने तत्र तादृश संबंध संबंधिनी इत्यत्र वह्निः गृह्यते तादृश संबंधः नियत संबंध संबंधिनी वह्नौ प्रबलेन प्रमाणेन ताद्रूप्य तद्विपर्ययाभ्याम् अपरिच्छिन्ने तत्र यदि न्यूनं प्रमाणं बाधते न्यूनं प्रमाणं तत्र साधयति चेत् तत्र चिंता नास्ति अनुमानस्य आवश्यकता भवेत् असन्निकृष्ट पदार्थः सः या बुद्धिः सा अनुमितिः यथा धूमस्य अनुपरत ऊर्ध्वगमनस्य अविच्छिन्न मूलां धूमरेखां पश्यति इत्युक्तं किल तदेव अनुपरत ऊर्ध्वगमनस्य अग्निसाहित्यं महानसादिषु नियतम् उपलब्धवतः अग्निसाहित्यं महानसादिषु नियतम् उपलब्धवतः पर्वते तद्दर्शनात् अग्निज्ञानम् इति ननु नियम इत्युक्ते अनुमिति इत्यर्थेन अनुमानम् इति उच्यते वा एवम् अनुमानं तत्र भवति भावे प्रत्ययः भवति अत्र व्याख्यातारः अपि एवमेव लिखन्ति अनुमानं ज्ञातसम्बन्धस्य एकदेशदर्शनात् एकदेशान्तरे असन्निकृष्टे बुद्धिः यस्मात् भवति तत् अनुमानम् इति करणव्युत्पत्त्या लिखन्ति अत्र तु अनुमानम् इत्यस्य तु भावव्युत्पत्तिः कर्तुं शक्यते किल भावे ल्युट् प्रत्ययः भवति अनन्तरं धातुः ल्युट् प्रत्ययः भावे ननु नियमावधारणाधीनत्वे कथं ताद्रूप्येण अपरिच्छिन्ने प्रवृत्तिः इति शो हि नियमः इतः आरभ्यते पश्यन्तु अनुमानविषये नैयायिकानां रीतिः तु अत्यन्तं स्पष्टा तथा स्पष्टता अन्यत्र न भवति नैयायिकवत् अन्यत्र न वदन्ति एव परन्तु शास्त्रदीपिकायां नूतना रीतिः वर्तते तत्र प्रभाकरः पृच्छति गृहीतग्राहित्वम् अनुमाने नास्ति इति भवता उच्यते किल कुतः गृहीतग्राहित्वं नास्ति नियम अवधारण अधीनत्वे कथं ताद्रूप्येण अपरिच्छिन्ने प्रवृत्तिः नियमावधारण अधीनत्वं भवता स्वीक्रियते परन्तु ताद्रूप्येण अपरिच्छिन्ने प्रवृत्तिः कथं ताद्रूप्येण अपरिच्छिन्ने प्रवृत्तिः कथम् ईदृशो हि नियमः यत्र यत्र धूमः तत्र तत्र अग्निः यद्यद् रसवत् तत्तद्रूपवत् तत्र अवयव प्रकरणे इदं तु स्पष्टीकृतं मणिकारादिभिः तत् तत्र तत्र तत् तत् इति तत् दीप्सा न कर्तव्या इति आशयः मया पूर्वमपि उक्तम् इति वर्तते मालती माधवे कश्चन श्लोकभागः तेन उदाहृतः जहि जगन्नाथ मे पापं तज्जहि यद्यत् पापं जगन्नाथ मे तत् जहि इति किमपि अस्ति परन्तु अस्य अपवादः वर्तते महीपा स भूमिपालः रघुवंशे वर्तते स भूमिपालः इति तत्र वर्तते किल इति चेत् तत्र अयं निर्णयः कृतः सत्यं कुत्रचित् भवति चेत् भवतु परन्तु अवयव प्रकरणे अवयव कथन काले द्विः वचनं तच्छब्दस्य अनावश्यकं न कर्तव्यं यो यो धूमवान् सः वह्निमान् यो यो धूमवान् सः वह्निमान् इत्येव वक्तव्यम् इति अस्तु यत्र यत्र धूमः तत्र तत्र अग्निः यद्यद् रसवत् तत्तद् रूपवत् इति परन्तु अत्र लिखन्ति भवतु एवञ्च पश्यतु एवमेव किल परिच्छेदः भवति
परिच्छेदो नाम निश्चयः। एवमेव किल परिच्छेदः भवति। एवञ्चेत् यावद्धूमम् अग्निसद्भावः अवगत एव। यो यो धूमवान् सः वन्यवान्। यत्र यत्र धूमः तत्र तत्र अग्निः इत्युक्तौ धूमवत्सु सर्वत्रापि अग्निः अवगतः। धूमवत्सु सर्वत्रापि अग्निः अवगतश्चेत् अनुमानस्य अपरिच्छिन्न विषयत्वं न संभवति। तदनन्तरम् अनुमितिः भवति। सा अनुमितिः अपरिच्छिन्न विषया इति कथं वक्तुं शक्यते? सर्वेषु धूमाधिकरणेषु वह्निर्ज्ञातश्चेत् किम् अवशिष्टमस्ति इति चेत् अत एव चोद्याद् बिभ्यतः केचित् असन्निकृष्टग्रहणं स्मरणाभिमान निरासार्थं व्याचक्षते। गृहीतग्राहित्वमेव अनुमानस्य स्वीकुर्वाणाः प्राभाकराः किं कृतवन्तः? इदं अत एव चोद्यात्, एतस्मादेव चोद्यात् इत्यर्थः। अत एव नाम अत एव हेतोः इत्यर्थः नास्ति। अत एव चोद्यात् बिभ्यतः केचित् प्राभाकराः शास्त्रे भाष्ये असन्निकृष्टग्रहणम् अस्ति किल, असन्निकृष्टग्रहणं स्मरण अभिमान निरासार्थं व्याचक्षते। स्मरण अभिमानं निरसितुं ते व्याचक्षते। गृहीतग्राहित्वमेव अनुमानस्य स्वीकुर्वाणाः ते अनुमानस्य गृहीतग्राहित्वं स्वीकुर्वन्ति। अवगतं वा? अनुमानं गृहीतग्राह्येव प्राभाकरमते। नूतनः कश्चन विषयः व्याप्तिग्रहणे अविद्यमानः अनुमितौ न भासते। एते तर्कताण्डवकाराः अपि तथैव वदन्ति। तर्कताण्डवग्रन्थः व्यासतीर्थैः विरचितः अत्यन्तं तत्र अनुभाव्यः ग्रन्थः। सम्यक् तत्र परिशीलनादिकं कुर्वन्ति। तत्र तत्त्वचिन्तामणेः यथाश्रुतार्थग्रहणं तर्कताण्डवेन एव भवति। यद्यपि तर्कताण्डवे उक्ताः युक्तयः अनन्तरकालीनैः खण्ड्यन्ते, तत्र अस्माकं तत्र अभिप्रायः न स्यादपि। तत्त्वचिन्तामणेः खण्डनं तु अस्माकम् अनिष्टमपि स्यात् कदाचित्, परन्तु तैः कथम् अनुवादः क्रियते तत् अस्माभिः अत्र अत्याश्चर्यं भवति। अनुवादसरणिः तेषाम् अत्यन्तम् उत्कृष्टा भवति। अस्तु, प्रकृतम् अनुसरामः। तत्र गृहीतग्राहित्वमेव तेपि स्वीकुर्वन्ति तर्कताण्डवकाराः, प्राभाकराश्च। इदानीं प्राभाकरः अत्र उच्यन्ते, तर्कताण्डवकाराः आधुनिकाः किल। तथापि न अप्रामाण्यं गृहीतग्राहित्वम् अस्ति चेदपि प्राभाकराः वदन्ति अनुमितेः अप्रामाण्यं नास्ति। कुतः? किं नाम प्रामाण्यं? तेषां मते अनुभूतित्वं प्रमात्वं न हि अगृहीतग्रहणं प्रमाणलक्षणम्। अनुभूतिर्हि तल्लक्षणम्। अनुमानञ्च गृहीतग्राहित्वेपि तत्र अनुमानं गृहीतग्राहि, स्मृतिभिन्नं ज्ञानम् अनुभवः, अनुमानं प्रमाणम् इति वदामः। तत्र पृच्छति, अरे गृहीतग्राही इत्युच्यते, अनुमानं प्रमाणम् इति उच्यते, वदतु अनुमानम् अनुभवः कथं भवति? अनुमानम् अनुभवः कथं भवति? गृहीतग्राहित्वे अनुभवत्वे न भवति किल इति चेत् इयं पङ्क्तिः कंठस्थीकृत्य स्थापनीया। प्रत्युत्पन्नलिङ्गकारणजन्यत्वेन संस्कारमात्रजन्यत्वाभावात् तत्र अनुमानं गृहीतग्राही इत्युच्यते, तथापि अनुमानम् अनुभवः इत्युच्यते। तत् कथम्? अनुमानम् अनुभवः इत्युच्यते तत् कथम् इति चेत् प्रत्युत्पन्नलिङ्गकारणजन्यत्वेन तत्र पश्यतु, संस्कारमात्रजन्यं ज्ञानं स्मृतिः, अनुमितिस्तु संस्कारमात्रेण न जन्यते। प्रत्युत्पन्नलिङ्गकारणजन्या भवति अनुमितिः। प्रत्युत्पन्नलिङ्गकारणजन्या अनुमितिः। प्रत्युत्पन्न नाम तदानीन्तन लिङ्गकारणमस्ति। लिङ्गकारणेनापि जन्यते किल, संस्कारमात्रजन्यत्वं नास्ति, अतः अनुभूतित्वमस्ति। अथ स्मृतिप्रमोषः तथा नास्ति। अनुमितिः स्मृतिरेव, परन्तु प्रमोषः कस्मान् नाश्रीयते? प्रमोषो नाम तत्र किं भवति? तत्र गमनं। प्रमोषः नाम तत्र नष्टं, प्रमोषः नाशः एव,
तत्र स्मृतिः जायते परन्तु सा स्मृतिः स्मृतेः स्मृतित्वांशः गच्छति। स्मृतित्वांशः कः? तदेवेदं तद्रजतं, तदेवेदं न तद्रजतं, तदेव तद्रजतम् इति स्मृतिः वस्तुतः तत्तांशस्य प्रमोषः इति स्वीक्रियते। प्रमोषः स्वीक्रियते। तथा वा इति चेत् तद्वत् अत्रापि स्मृतिप्रमोषः, स्मृतित्वस्य प्रमोषः। स्मृतित्वं न ज्ञायते इति चेत् न प्रत्युत्पन्न कारण सद्भावात्। प्रत्युत्पन्न कारणं वर्तते, प्रत्युत्पन्नं नाम अव्यवहितं कारणम् अत्र वर्तते, अव्यवहितं कारणम् अत्र वर्तते। संस्कार अतिरिक्त कारण असद्भावेन हि इदं रजतम् इत्यत्र अनुभवरूपस्यापि रजतज्ञानस्य बलास्मृतित्वम् आश्रित्य प्रमोषः अङ्गीकृतः। तत्र स्मृतित्वस्य प्रमोषः। पश्यतु, संस्कार अतिरिक्त कारणं रजतांशे नास्ति। इदं रजतम् इत्यत्र रजतस्य स्मरणम्, इदं रजतम् इत्यत्र रजतस्य स्मरणम्, अनन्तरम् इदमंशस्य ग्रहणम्। इदं खलु प्रभाकरमतं। तत्र तु रजतस्य स्मरणम् इति भवता किमर्थम् अङ्गीकृतं? रजतस्य संस्कार अतिरिक्त कारणं नास्ति, लौकिकसन्निकर्षः कोऽपि नास्ति। नैयायिकास्तु ज्ञानलक्षणा प्रत्यासत्तिं वदन्ति, परन्तु इदं ते नाङ्गीकुर्युः किल। तर्हि संस्कार अतिरिक्तं कारणं रजतांशे नास्ति इत्यत्र इदं रजतम् इति अनुभवरूपं वर्तते। रजतम् अनुभवामि इत्येव स वदति, जनः वदति रजतम् अनुभवामि इत्येव वदति। अनुभवरूपस्यापि रजतज्ञानस्य बलात् स्मृतित्वम् आश्रित्य, बलात् इत्यनेन स्वस्य अनिष्टत्वं वदति पार्थसारथिमिश्रः। प्राभाकरमतं किल तत्। बलात् स्मृतित्वम् आश्रित्य प्रमोषः अङ्गीकृतः। स्मृतिप्रमोषः, प्रमुष्टा स्मृतिः, स्मृतिः तत्र प्रमुष्टा न ज्ञायते इति यावत्। अत्र तु लिङ्गस्य अनुभवकारणस्य सद्भावात् अयुक्तं प्रतीतिसिद्धस्य अनुभवरूपस्य, प्रतीतिसिद्धस्य अनुभवरूपस्य अनुमानस्य अपन्नवेन स्मृतिप्रमोष अङ्गीकरणम् इति। अत्र स्मृतिप्रमोष अङ्गीकरणम् अयुक्तं। स्मृतिप्रमोषः नाम स्मृतित्वं न ज्ञायते इति यावत्, स्मृतित्वं न ज्ञायते इति। वस्तुतः अनुमानं स्मृतिरेव इति। सोऽयं येषाम् अकारणकस्त्रासः इति वदति। तत्र अकारणक, तत्र गृहीतग्राहित्वमस्ति, तथापि अनुमितिः प्रमाणं भवति, प्रमा भवति। अनुभूतिः प्रमा इति प्रमायाः लक्षणम् इति। सोऽयं येषाम् अकारणकस्त्रासः, ते वदन्ति तेषां त्रासः कः? त्रासो नाम भयं। किं भयं? अनुमितिः गृहीतग्राहिणी भवति, तस्याः अनुमितेः अगृहीतग्राहित्वं कथं वक्तुं शक्यते इति तेषां भयम्। अकारणकस्त्रासः। तथा हि यदि यावद्व्याप्यव्यापकसद्भावः अवगतः स्यात् तथा गृहीतग्राहित्वम् आशङ्केतापि। सर्वत्र सम्यक् पृच्छति, सर्वत्र व्याप्यव्यापकभावः अवगतो वा? तथा नावगतः। किं वयं जानीमः सर्वेषु धूमवत्सु वह्निमत्वम् अस्ति इति? तत्र देशान्तरे धूमवती वह्निरस्ति इति भवता कथं ज्ञातं? नैयायिकास्तु सामान्यलक्षणा प्रत्यासत्तिं ब्रूयुः। सामान्यलक्षणा प्रत्यासत्य धूमत्वेन रूपेण निखिलधूमानाम् अवगतिः, वह्नित्वेन रूपेण निखिलवह्नीनाम् अवगतिः। तदनन्तरं धूमत्वावच्छिन्नस्य वह्नित्वावच्छिन्नस्य च व्याप्तिग्रहणं भवति इति नैयायिकमतं भवितुमर्हति। परन्तु अहं सामान्यतः पृच्छामि, यावत्सु धूमाधिकरणेषु वह्निः अवगतो वा? नावगतः। न त्वेवमस्ति। महानसादिष्वेव हि दृष्टान्तधर्मेषु प्राक् अनुमानात् धूमस्य अग्निसाहित्यम् अवगतं न सर्वत्र। महानसादिष्वेव हि दृष्टान्तधर्मेषु अनुमानात् प्राक् धूमस्य अग्निसाहित्यम् अवगतं न सर्वत्र। प्रमाण असंभवात्। यथा च असंभवः तथा न्यायरत्नमालायामेव प्रपञ्चितम् इति। तत्र इदं तु तत्रास्यादृष्टिमात्रेण गमकः सहचारिणः इति। विपक्षे अदृष्टि, तत्र विपक्षे अदृष्टिमात्रेण अदर्शनमात्रेण सहचारिणः गमकः भवति। सहचारिणः
वह्नेः धूमः गमकः भवति सर्वेष्वपि धूमवत्सु वह्निमत्वं न ज्ञातं किं ज्ञातं केषुचित् धूमवत्सु वह्निमत्वं ज्ञातम् अन्यत्र तु धूमवत्सु वन्यभावः विपक्षे वह्निशून्ये धूमः नावगतः वह्निशून्ये धूमो नावगतः तत्र अदृष्टिमात्रेण गमकः सहचारिणः इति न्यायरत्नमालायामेव प्रपञ्चितम् इति किं प्रपञ्चितम् इति वदति दृष्टान्तधर्मिष्वेव बहुशः अग्निसाहित्यम् उपलब्धवतः अनग्नौ च क्वचिदपि प्रयत्नेन अन्विष्यमाणे धूमम् अदृष्टवतः दृष्टान्तधर्मिष्वेव महानसादिष्वेव बहुशः अग्निसाहित्यम् उपलब्धवतः अनग्नौ च क्वचिदपि प्रयत्नेन अन्विष्यमाणे धूमम् अदृष्टवतः इदानीन्तन महानसेषु धूमः एव न दृश्यते किल धूमः न दृश्यते संशयः अस्ति यतः यत्र कुत्रापि अस्माभिः महानसादौ तत्र नूतन गृहं भाटकार्थं पृच्छते चेत् ते पृच्छन्ति भवद्भिः काष्ठेन पाकः क्रियते वा तत्र सर्वं धूममयं भवति अनन्तरम् अङ्गाराः उपयुज्यन्ते वा इत्यादिकं पृच्छन्ति परन्तु दैवात् अहं काष्ठेन पाकं न जानामि काष्ठेन कर्तुं न जानामि स्त्रियः कुर्वन्ति अहं न जानामि परन्तु अङ्गारेषु करोमि तत्र तावान् धूमः न भवति अङ्गारेषु क्रियते चेत् परन्तु धूमः अवश्यं भवति परन्तु ते जनाः ये तत्र नवीनरीत्या पाकं कुर्वन्ति तेपि अस्माकं सविधे पृच्छन्ति तत्र क्षीरादिकं तत्र तप्यते चेत् बहु समीचीनं भवति प्राचीनकाले इदानीम् अस्माभिः अङ्गारेषु मया तु नवीनरीत्या वायौ एव क्षीरतापनं क्रियते मम सविधे तद् वर्तते परन्तु अस्माकं गृहे तावत् तदपि तत्र अङ्गारेष्वेव किं कुर्वन्ति तत्र पचन्ति वा तापयन्ति परन्तु प्राचीन पद्धतिः का भवद्भिः ज्ञायते वा क्षीरस्य तापनं तत्र पिटकानि वर्तन्ते किल गोमय पिटकः शुष्क गोमयमस्ति किल तेन पिटकं भवति तत्रैव गोक्षीरं तापयन्ति तदानीं किं भवति बहु स्वादुतमं भवति गन्धोऽपि समीचीनः भवति गोसम्बन्धी किल तत् गोसम्बन्धः तत्र वर्तते इति अनन्तरं प्राचीनकाले अन्यदपि मया ज्ञातं तदा माच् बाक्स् इदानीं वर्तते किल माचस् इति वदन्ति तद् नासीत् तदर्थं किं कुर्वन्ति ते रात्रौ पिटकेषु अग्निं स्थापयन्ति ईषत् स्थापयन्ति तद् क्रमेण किञ्चित् किञ्चित् वर्धते पूर्णरात्रिपर्यन्तं तथैव तिष्ठति प्रातः ततः तत्र नयन्ति इदानीन्तन सौकर्यं तु तदानीन्तनकाले नासीत् अत एव किल प्रसिद्धः वृत्तान्तः वर्तते दीहितिकारः रघुनाथशिरोमणिः बाल्ये आसीत् तस्य पिता नासीत् माता रघुनाथम् उक्तवती त्वं गत्वा वासुदेवसार्वभौमः इति महान् तार्किकः आसीत् तत्र तस्य सविधे गत्वा तस्य गृहं प्रति गत्वा अग्निम् आनय इत्युक्तवती माता अयं वासुदेवसार्वभौमः सार्वभौमपरिष्कारः इत्युच्यते किल महान् आसीत् तस्य गृहं प्रति गतवान् गत्वा अग्निं देहि इत्युक्तवान् तदानीं सः उक्तवान् अग्निं देहि इति वदति भवान् कथं नयति तदानीम् अयम् उक्तवान् भवान् ददातु नयनं मदधीनम् इत्युक्तवान् अस्तु इति झटिति अग्निः आनीतः नीचैः वर्तमानाः सिकताः वर्तन्ते किल सिकताः हस्ते गृहीतवान् सिकतानाम् उपरि अग्निं स्थापय इत्युक्तवान् तदानीं दृष्टं तेन अयं महान् बुद्धिमान् अस्ति इति कृत्वा वासुदेवसार्वभौमेन सह पाठितः दीहितिकारस्य रघुनाथशिरोमणेः गुरुः वासुदेवसार्वभौमः अत एव स्वग्रन्थेषु सर्वत्र सार्वभौमपरिष्कारः इति विलिख्य खण्डनमपि करोति सर्वत्र तदनन्तरं वासुदेवसार्वभौमः किं कृतवान् एतावत् त्वया पठितं तदपेक्षया अधिकं पठनीयं त्वया इति सः
मिथिलां प्रति प्रेषितः नवद्वीपात् मिथिलां प्रति प्रेषितः मिथिलायां पक्षधरमिश्रः आसीत् पक्षधरमिश्रस्य शिष्यः रघुनाथशिरोमणिः तत्र महान् वाक्यार्थः सञ्जातः गुरुणा साकं तत्र सामान्यलक्षणविषये तस्य शिष्यः आसीत् प्रत्युपकाररूपेण मिश्रलक्षणमिति तत्र तत्र विलिख्य तदपि खण्डितवान् तस्यापि खण्डनं कृतवान् तत्र मिश्रलक्षणमिति भवति किल तत्र केषुचित् स्थलेषु खण्डितवान् केषुचित् स्थलेषु न खण्डितवान् अपि परन्तु खण्डितवान् स्वस्य अभिप्रायं तत्र लिखितवान् अस्य खण्डदेवाचार्यस्य शिष्यः शम्भुभट्टः अपि खण्डयति किल खण्डदेवाचार्य परन्तु वेदान्ते न खण्ड्यते वेदान्तग्रन्थेषु तथा न गुरुद्रोहः भवति वेदान्तग्रन्थेषु गुरोः सविधे अधीत्य तस्य मतं न खण्डनीयम् इत्यस्य वेदान्तेषु तथा नियमः यतः नियमबद्धतया वेदान्तप्रवचनं भवति इदानीन्तनकाले सर्वम् एकरूपमेव वर्तते भवतु तत्र आह च साहित्ये मितदेशत्वात् प्रसिद्धे वह्निधूमयोः व्यतिरेकस्य च दृष्टेः गमकत्वं प्रकल्प्यते सम्यक् अस्ति यत्र वह्निधूमयोः साहित्ये प्रसिद्धे मितदेशत्वात् मितदेशत्वात् मित नाम ज्ञातदेशत्वात् साहित्ये मितदेशत्वात् प्रसिद्धे वह्निधूमयोः मितदेशत्वात् वह्निधूमयोः साहित्ये प्रसिद्धे अथवा मित इति शब्दस्य परिमित इत्यपि वक्तुं शक्यते परिमितदेशत्वात् वह्निधूमयोः साहित्ये प्रसिद्धे सति व्यतिरेकस्य च अदृष्टेः व्यतिरेकोऽपि न दृष्टः नाम वन्यभाववति धूमः न दृष्टः गमकत्वं प्रकल्प्यते ममत्व अदृष्टिमात्रेण गमकः सहचारिणः इति च वार्तिकम् अदृष्टिमात्रेण गमकः सहचारिणः कृते धूमः गमकः भवति अदृष्टिमात्रेण अन्यत्र न दृष्टं तावदेव ततश्च किं भवता वक्तुमिष्टमत्र अनिमित्सता न सर्वेषां धूमवताम् अग्निमत्ता अवगन्तव्या न धूमवन्तः सर्वेपि वह्निमन्तः इति भवता नावगन्तव्यम् अस्ति नापि सर्वत्र अनग्नौ धूमस्य अभावः अग्निशून्ये धूमस्य अभावोऽपि नावगन्तव्यः तत्र नापि सर्वत्र अनग्नौ अग्निशून्ये धूमस्य अभावः नास्ति इति नार्थः वक्तव्यः नावगन्तव्यः इत्यर्थः अग्निशून्ये सर्वत्रापि धूमस्य अभावः अस्त्येव न अवगन्तव्यः एकैक ह्रदः जलं तत्र अन्यत्र मठः अन्यत्र सर्वत्र गत्वा अत्र अग्निः नास्ति धूमोऽपि नास्ति इति सर्वत्र अवगन्तुं न शक्यते भूयोग्नि साहित्यं व्यभिचारा अदर्शनम् इत्येतावदेव अनुमानार्थिभिः अभ्यर्थनीयं नाधिकं किञ्चित् भूयसः अग्निसाहित्यं ज्ञातव्यं व्यभिचार अदर्शनं ज्ञातव्यं यावत्पर्यन्तं व्यभिचारः अतएव व्यभिचार अदर्शनम् इति अस्माभिः उच्यते कदाचित् व्यभिचारः ज्ञायते चेत् अनुमितिः पतिष्यति तावदेव अनुमितिः शास्त्रजन्य ज्ञानं नास्ति ज्ञायते वा अनुमितिः शास्त्रव्यतिरिक्तं सर्वमपि कदाचित् आभासः भवितुम् अर्हति तत्र पश्यतु प्रत्यक्षमपि अस्ति तत्र केचन तैमिरिकजनाः वर्तन्ते तैमिरिकगुहासु वर्तमानाः जनाः तस्मिन् प्रान्ते सर्वेपि तैमिरिकाः तिमिरदोषार्दिताः तेषां तु ज्ञानम् एकरूपमेव भवति तावता तज्ज्ञानं प्रमा इति वक्तुं शक्यते वा कदाचित् 20 वर्षानन्तरं नगरं प्रति आगच्छन्ति कश्चन वैद्यः चिकित्सां करोति इदानीम् अन्यथा भाति चेत् पूर्वम् एतावत्पर्यन्तं जातं प्रत्यक्षं किं भ्रमः एव अनुमितिरपि कदाचित् अप्रमाणमिति ज्ञातुं शक्यते शास्त्रं तु तथा नास्ति शास्त्रं तु तथा नास्ति यतः दोषमूलकत्वं शास्त्रे नास्ति यत्विदं यत्र यत्र धूमः तत्र तत्र अग्निरिति ज्ञानं तद् अनुमानमेवेति तत्रैव उक्तम् इदमेव न्यायरत्नमालायां विशेषः यत्र यत्र धूमः तत्र तत्र अग्निः इति ज्ञानमस्ति किल तत् अनुमितेः आकारः इति वदन्ति इदं नूतनं पर्वतो वह्निमान् इति तु पर्वतो वह्निमान् इति अनुमितेः आकारो वा अनुमितेराकारः भाट्टमते पर्वतो वह्निमान् इति अनुमितेराकारः स्वीक्रियते परन्तु यत्र यत्र धूमः तत्र तत्र अग्निः इत्यस्य
सोऽपि अनुमितेराकारः यतः सर्वेषु धूमवत्सु वह्निमत्वं तत्र अवगतमस्ति सर्वेषु धूमवत्सु वह्निमत्वम् अवगतं चेत् तत् व्याप्तिग्रहणकाले अवगतं वा नावगतं व्याप्तिग्रहणकाले सर्वेषु धूमवत्सु वह्निमत्वं नावगतं किल साहित्ये मितदेशत्वादिति किल उक्तं भवता तर्हि तु व्याप्तिग्रहणकाले सर्वेषु धूमवत्सु वह्निमत्वं नावगतमिति कृत्वा यत्र यत्र धूमः तत्र तत्र वह्निः इति अस्ति किल इदं तु व्याप्यव्यापकभाव अवग्रहणं तर्हि व्याप्त्याकारः कः वा इति वा एवमेव व्याप्तिग्रहणम् इदमेव धूमः तत्र अग्निः व्याप्ति तदेव अनुमानं च तत्र ज्ञातसम्बन्धस्य उपजायमानम् इदं ज्ञानं यः पुरुषः महानसादिषु धूमवत्सु वह्निमत्वं जानाति स च पुरुषः तत्र अनग्नौ धूमाभावं च जानाति सर्वत्र धूमवत्सु वह्निमत्वं न जानाति सर्वत्र अनग्नौ धूमाभावं च न जानाति इदमेव सम्बन्धग्रहणम् इत्युच्यते अनन्तरम् एतादृशज्ञानं भवति यत्र यत्र धूमः तत्र वह्निः इदं तु ऐन्द्रियकज्ञानं न भवति परोक्षरूपत्वात् परोक्षरूप सर्वत्र सन्निकर्षः अस्ति वा नास्ति सर्वे धूमवन्तः वह्निमन्तः इति ज्ञानं प्रत्यक्षं न भवति अतः इदं तु अनुमानमेव तत्र व्याख्याने लिखितं तद् मार्क् कृत्वा स्थापयन्तु अनन्तरमपि मूले आगच्छति अन्येपि अतीत अनागत व्यवहित विप्रकृष्टाः सर्व एव धूमवन्तः अग्निमन्तः धूमवत्वात् परिदृश्यमान महानसादिवत् अनागत अतीत विप्रकृष्ट व्यवहित धूमवन्तः सर्वेपि अग्निमन्तः धूमवत्वात् परिदृश्यमान महानसादिवत् इति अनुमानं भवति इदम् अनुमानमेव किल तर्हि धूमवन्तः सर्वेपि वह्निमन्तः इति अनुमानेनैव ज्ञायते तार्किकास्तु इदं न स्वीकुर्युः ते न स्वीकुर्युः परन्तु तर्हि भूयो दर्शनं कथं सम्भवति भूयो दर्शनं तु भवितुमर्हति भोः महानस चत्वरादिषु धूमवत्सु वह्निं तु गृह्णाति भूयो दर्शनं नाम भूयस्सु अधिकरणेषु दर्शनं तद् भवितुमर्हति तत्र चिन्ता नास्ति सर्वत्र दृष्टं वा सर्वत्र न दृष्टम् इदमेव कार्यं वा तस्य सर्वत्र न दृष्टं द्रष्टुमपि न शक्नोति तर्हि तत् कथं ज्ञायते सर्वत्र धूमवत्सु वह्निः वर्तते इति कथं ज्ञायते अनुमानेन अतीताः अनागताः विप्रकृष्टाः व्यवहिताश्च ये धूमवन्तः वर्तन्ते ते सर्वेपि वह्निमन्तः इति धूमवत्वादेव हेतोः अनुमिनोति परिदृश्यमान महानसादिवत् इति अवगतं वा तथा च इदं नूतनं यत्तु इदं यत्र यत्र धूमः तत्र तत्र अग्निरिति ज्ञानं तद् अनुमानमेवे तत्र उक्तम् इतः परं प्रश्नः भवति किल पर्वतो वह्निमान् इत्यस्ति किल तस्य का गता सर्वं वदति ननु नन्वेवपि अनेनैव सामान्य अनुमानेन सर्वधूमवताम् अग्निवत्ता अवगतेति यत् पुनः पर्वतादिदेशविशेषेषु धूमदर्शनात् अग्नि अनुमानं तस्य गृहीतग्राहित्वं तदवस्थमेव स्यात् अस्तु सर्वेषु धूमवत्सु वह्निमत्वम् अनुमानरूपम् इति भवता उक्तम् अङ्गीकरोमि अगृहीतग्राहित्वं जातम् अङ्गीक्रियते अगृहीतग्राहित्वम् अङ्गीक्रियते तर्हि पर्वतो वह्निमान् इति ज्ञानमस्ति किल तद् गृहीतग्राहि जातं सर्वेषु धूमवत्सु वह्निमत्वम् अनुमितं चेत् तत्र पर्वतोऽपि अन्तर्गतः किल पर्वते वह्निमत्वं ज्ञातमेव इति चेत् मैवं सामान्यविशेषभेदः वर्तते इति तत्र तु सामान्यतः सर्वेषु धूमवत्सु वह्निः अवगतः परन्तु विशेषरूपेण पर्वतत्वविशिष्टे वह्निमत्वं तु नावगतं किल इति इदं तु श्वः वदामि वा